अथ अष्टादशोऽध्यायः The youthful sage Shringi utters an imprecation against King Parikshit. Suta uvacha यौ वै द्रौण्यस्त्र विप्लुष्टो न मातुरुदरे मृतः अनुग्रहात् भगवतः कृष्णस्याद्भुतकर्मणः ब्रह्मकोपोत्थिताद्यस्तु तत्क्षकात् प्राणविप्लवात् न सम्मुमोहोरुभयात् भगवत्यर्पिताशयः उत्सृज्य सर्वतः सङ्गं विज्ञाताजितसंस्थिता वैयासकेर्जहौ शिष्यो गङ्गायां स्वं कलेवरं नोतमश्लोकवार्तानां जुषतां तत्कथामृतं स्यात् सम्भ्रमोऽन्त कालेऽपि स्मरतां तत्पदाम्बुजं तावत् कलिर्न प्रभवेत् प्रविष्टोऽपि ह सर्वतः यावदीशो महानो व्यामा भीमन्यव एकराड् यस्मिन्निह यर्ह्येव भगवानुत्ससर्जगां तदैवेहानुवृत्तोऽसा वधर्मप्रभवकलिः नानुद्वेष्टे कलिं साम्राट् सारङ्गं निवसारभोग कुशलान्याशु सिद्ध्यन्ति नेतराणि कृतानि यत् किं नु बालेषु शूरेण कलिना धीरभीरुणा अप्रमत्तप्रमत्तेषु यो वृको नृष वर्तते उपवर्णितमेतद् पुण्यं पारीक्षितं मया वासुदेव कथोपेताम् आख्यानां यदपृच्छत या कथा भगवतः कथनीयोरुकर्मणः गुणकर्माश्रयपुंभिः संसेव्यास्तबभूषुभिः ऋषय उवाच श्रोतजीवसमासौम्य शाश्वतीर्विशदं यशः यस्त्वं शंससि कृष्णस्य मर्त्यानाममृतं हि नः कर्मण्यस्मिन् नाश्वासि धूम्रात्मना भवान् आपाययति गोविन्द पादपद्मासदं मधु तुलयामलवेनापि न स्वर्गं न पुनर्भवं भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः को नाम तुप्येद रसवित्कथायां महत्तमैकान्तपरायणस्य नान्तं गुणानामनुगुणस्य जग्मुर्योगेश्वरो मे भवपाद्ममुख्यः तन्नो भवान् वै भगवत् प्रधानो महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रुतां नो वितनोतु विद्वन् स वै महाभागवतः परीक्षेत् येनापवर्गाख्यमदभ्र बुद्धि ज्ञानेन वैयास वैयासाकिशब्दितेन भेजे खगेन्द्रध्वजपादमूलं तन्न परं पुण्यसंवृत्तार्थमाख्यानमत्यद्भुतयोगनिष्ठम् आख्यह्यनन्ताचरितोपन्नं परिपारीक्षितं भागवताभिरामं सूत उवाच अहो वयं जन्मभृतोऽद्यहासं वृद्धानुवृत्त्यापि विलोमजाता दौष्कुल्यमादिं विधुनोति शीघ्रं महत्तमानामभिधानयोगः कुत पुनर्गृणोतु नाम तस्य महत्तमैकान्तपरायणस्य योऽनन्तशक्तिर्भगवानन्तो महद्गुणत्वाद् यमनन्तमाहु एतावतालं ननु सूचितेन गुणैरसाम्यानतिशायनस्य हित्वेतरान् प्रार्थयतो विभूतिर्यस्याङ्घ्रिरेणुं
जुषतेन भीप्सोः अतापि यत्पादनकावसृष्टं जगद्विरिञ्चोपहृतार्हणाम्भः शेषं पुनात्यन्यतमो मुकुन्द को नाम लोके भगवत्पदार्थ यत्रानुरक्ता सहसैव धीरा व्यपोह्य देहादिषु सङ्गमूढं व्रजन्ति हंस्यमन्त्यं यस्मिन्नहिंसोपशमः स्वधर्म अहं हि पृष्टोर्य मनोभवद्भिः आचक्ष आत्मवगमोऽत्र यावान् नमः पतन्त्यात्मसमं पतत्रिनस् तथा समं विष्णुगतिं विपश्यत एकदा धनुरुद्यम्य विचरन् मृगयां वने मृगाननुगतः श्रान्त क्षुधितस्तृषितोऽभृशं जलाशयमचक्षान प्रविवेश तमाश्रमं धदर्श मुनिमासीनं शान्तं मिलितलोचनं प्रतिरुद्धेन्द्रियप्राणमनोबुद्धिमुपारतं स्थानत्रयात्परं प्राप्तं ब्रह्मभूतमविक्रियम् विप्रकेन जटाचन्नं रौरवेनाजिनेन च विशुष्यत्तालुरुदुकं तथा भूतमयाचत अलप्ततृणभूम्यादेर्सम्प्राप्ताद्य सोऽनृतः अवज्ञातमिवात्मानं मन्यमानश्चुकोपः अभूतपूर्वसहसा शत्रुभ्यामर्दितात्मनः ब्राह्मणं प्रत्यभूत् ब्रह्मन् मत्सरो मन्युरेव च स तु ब्रह्म ऋषेरंसे मुरगं नृषा विनिर्गचन् धनुष्कोट्या निधाय पुरमागमत् एष किं निभृताशेष करणो मिलिते क्षणः मृषा समाधिराहोस्वे किं नो स्यात् क्षत्रबन्धुभिः तस्य पुत्रोऽति तेजस्वी विहरन् बालकोर्भकै राज्ञगं प्रापितं तातं श्रुत्वा तत्रेदमब्रवीत् अहो अधर्मः पालानां पैव्नां बलिभुजामिव स्वामिन्यगं यद्दासानां द्वापराणां शुनामिव ब्राह्मणै शत्रुबन्धुर्हि द्वारपालो निरूपित सकतं तद्गृहे ध्वास्तः सभाण्डं भोक्तुमर्हति कृष्णे गते भगवति शास्त्रयुत्पतगामिनां तद्भिन्सेतु नद्याहं शास्मि पश्यत मे बलम् इत्युक्त्वा रोषताम्राक्षो वयस्यान् रोषि बालकः कौशिक्याप उपस्पृश्य वाग्वज्रं विससर्जः इति लाङ्घितमर्यादं तक्षकसप्तमीहनि दंशयति स्म कुलाङ्गारं चोदितो मे तद्रुहं ततोऽभ्योत्याश्रमं बालो गले सर्पकलेवरं पितरं वीक्ष्य दुःखार्तो मुक्तकण्ठोरुरोधः स वा आङ्गिरसो ब्रह्मन् श्रुत्वा सुतविलापनम् उन्मील्य शनकैर्नेत्रै दृष्ट्वा स्वांसे मृतोरगं विसृज्य पुत्रं प्रपच्छ वत्स कस्मादिरोदिषि
केन वा ते अपकृतम् इत्युक्त स न्यवेदयत्। निशम्य सप्तमतदर्हं नरेन्द्रं स ब्राह्मणो नात्मजमभ्यनन्दत्। अहो बतां हो महदज्ञते कृत मल्पीयसी द्रोह उरूर्धमोद्धृत। न वै नृभिर्नरदेवं पराख्यं सम्मातोमर्हस्य विपक्य बद्धे। यत्तेजसा दुर्विषहेण गुप्ता विदन्ति ब्रह्मभद्राण्य कुतो भया प्रजा। अलक्ष्यमाणो नरदेवनाम्नि रताङ्गपाणा वयमङ्गलोकः। तदा हि चौरप्रचुरो विनङ्क्ष्य त्यरक्ष्यमाणो विवरोतवत्क्षणात्। तदद्य न पापमुपैत्यनन्वयं यन्नष्टनाथस्तव सोर्विलुम्पकात्। परस्परं नग्नति शपन्ति वृञ्जते पशूंस्त्रियोर्तान् पुरोदस्य वो जना। तदार्थधर्मश्च विलीयते नृणां वर्णाश्रमाचारयुतस्त्रयीमयः। निवेशितात्मनां शूनां कपीनामिव वर्णसङ्करः। धर्मपालो नरपति स तु सम्राड् बृहच्छ्रुव साक्षान्महाभावतो राजश्रीहय मेघयाट। श्रुतृश्रमयुतो दीनो नैवास्मच्चापमर्हति। अपापेषु स्वभृत्येषु बालो नापक्वबुद्धिना। पापं कृतं तद्भगवान् सर्वात्मा क्षन्तुमर्हति। तिरस्कृता विप्रलब्धा शप्ता क्षिप्ता हता अपि नास्य तत्प्रतिकुर्वन्ति तद्भक्ता प्रभवोऽपि हि। इति पुत्रकृताघ्येन सोऽनुतप्तो महामुनि स्वयं विप्रकृतो राज्ञा नैवाकं तदचिन्तयत्। प्रायशः साधवो लोके परे द्वन्द्वेषु योजिता न व्यतन्ति न हृष्यन्ति यत आत्मा गुणाश्रय। इति श्रीमद्भागवतमहापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे विप्रशापोपलम्भनं नाम अष्टादशोऽध्यायः। जानकीकान्तस्मरणं जय जय राम राम। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द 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 गोविन्द।